वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरमसन्दिग्धं सारवद्विश्रुतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञामनीषिणः। तङ्ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। अयुन् अयुन् ऋलुक् ऋलक् ये ओङ् एओ ऐ औच् ऐ औच् हयवरट् हयवरट् लण् लण् ञमनम् न्यामानानाम् झभै झभै घढधश् घढधश् जबगडदश् जबगडदश् खफ छठथ चटतौ खफ छठथ छठठौ कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि अकुगविसर्जनीयानां कण्ठः सर्जनीयानां कण्ठः ऋचुयशानां तालु ऋचुयशानां तालु ऋटुरशानां मूर्धा ऋतुरषाणां मूर्धा लुतुलसानां दन्ताः लुतुलसानां दन्ताः उपपद्मानीयानाम् ओष्ठौ भूपद्मानीयानाम् ओष्ठौ ज्ञामङ्गणानां नासिका च यामानानां नासिका च ये दयितोः कण्ठतालु एदैतोः कण्ठतालु ओदौतोः कण्ठ
प्लस ओष्टम संधिं कृत्वा विकल्पेन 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 कन्तोष्टं वा कन्तौष्टम् अ प्लस ओ वृद्धिरेचि सूत्रेण वृद्धिः भवति विकल्पेन गुणः अपि दन्तोष्टम अथवा दन्तौष्टम समासे समासे वृद्धिः विकल्प्यते ओष्ट वर्णे परे ओत्वोष्टयोः इति सूत्रमस्ति अवर्णान्तात् उत्तरस्य ओत्वोष्टयोः विकल्प वृद्ध्यादेशः वृद्धि अभावे गुणादेशः भवति राइट Yes. ओदौ तोगो कण्ठौष्ठम् ओदौतोः कण्ठौष्ठम् तद्वत् वकारस्य दन्तौष्ठम् अकारस्य दन्तौष्ठम् दन्तवन्तौष्ठम् जिह्वामूलीयस्य जिह्वामूल्यम् जिह्वामूलीयस्य जिह्वामूल्यम् नासिकानुस्वारस्य नासिकानुस्वारस्य रामो राजमनिः सदा विजयते रामं रमेशं भजे रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिगता निशाचरचमो रामाय तस्मै नमः रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामास्तास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर तिप्तस्झि तिप्तस्थि सिप्तस्त सिप्तस्थ मिप्वस्मस् मृप्वस्मस् त आतां झ त आताञ्झ थास् आथां ध्वम् थास् आथां ध्वम् इट् वहि मगिङ् इट् वहि महिं इदानीं वदतु राम व्यच् व्यच् धातोः सार्वधातुक लकार रूपाणि ओके एषः धातुः सम्प्रसारणं कृत्वा सम्प्रसारणं भवति कदा भवति ङिति प्रत्यये परे यस् व्यच् प्लस श प्लस तिप व्यच् v some v and which anantaram which एव which which यकारस्य स्थाने इकारादेशः सम्प्रसारणात् च सम्प्रसारणेन सम्प्रसारणम् इति वकारस्य सम्प्रसारणं न भवति which एव भवति राइट यकारस्य स्थाने इकारादेशः इकारात् परः अकारः अस्ति इकारस्य सम्प्रसारणसंज्ञा अस्ति अतः सम्प्रसारणात् च इति सूत्रेण इ प्लस् अ इ एव इ इत्यस्य वर्णस्य सम्प्रसारणसंज्ञा अपि अस्ति अतः सम्प्रसारणे परे सम्प्रसारणं न भवति
अतः वकारस्य सम्प्रसारणं न भवति। वकार प्लस इ वि विच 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 इति रूपम्। अनन्तरं विच प्लस विच प्लस श विच प्रस्ति विचति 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 विचतः विचन्ति विचसि विचतः विचथ विचामि विचावः विचामः विच विच विचामः तत् विचामः विचति विचतः विचन्ति विचसि विचतः विचथ विचामि चामि विचावः न विचावः तु विच्छावः। चकारः नास्ति पुनः चकारः नास्ति। न तु विचामि विच्छामि न तु विचामि विच्छा विचावः विचामः विच्छावः अस्ति वा न विचावः एव विचावः विचामः विचामि विचावः विचामः वदतु पुनः विचामि विचावः विचामः पुनः विचामि विचावः विचामः विचामि न तु विच्छामि न विचामि विचावः विचामः विचामि विचावः विचामः तदेव न तु विच्छामः विच्छावः न। अनन्तरं लङ्लकार लङ्लकार न आवश्यकम् इदानीं वाचस्पति भवान् उचि इति धातुः पूर्वं दृष्टम् अस्माभिः। उचि किं रूपं लङ् रूपं वदतु। उच्छत् उच्चत् औच्यत् औच् औच्यत् किन्तु कथम् औच्यत् रूपं आ प्लस उ चेचा उचि इति एषः धातुः इदित् धातु इदित्वात् इदित्वात् इदितो नुम् धातोः इदितो नुम् न एकनिमिषं चिन्तयतु। इदितोः नुम् धातोः सूत्रेण नुम् भवति उञ्च् तदनन्तरं किं भवति नुम् स्वरः श न श प्लस् तिप् अथवा श प्लस् लङ्लकारे तकार भवतु अट्टागमः अपि अस्ति भवतु अट्टागमः लङ्लकारे अट् आगमः अपि भवति। अत्र कीदृशः प्रत्ययः अस्ति धातोः परः कीदृशः प्रत्ययः अस्ति धातोः परः सार्वधातुक अपित् सार्वधातुक अपित् प्रत्ययः अस्ति भवतु। सार्वधातुक अपित् प्रत्यये परे किञ्चित् भवति वा तत्र सार्वधातुक अपित् प्रत्यये परे राम किं भवति किञ्चित् भवति वा रूपं न पश्यतु किं भवति सार्वधातुक सार्वधातुक अपित् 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 ङित्वत् भवति
ङिति प्रत्यये ङित् प्रत्यये परे किं भवति? किञ्चित् भवति वा? नकारस्य किञ्चित् परिवर्तनं भवति वा न भवति? तदेव प्रश्नः। नकारस्य उपधानकारस्य परिवर्तनं किञ्चित् परिवर्तनं भवति वा न भवति वा? ङित् प्रत्यये परे तदेव प्रश्नः। यत्तु रूपं भवान् उक्तं तत्तु तद्रूपं शुद्धरूपमेव चिन्तयामि शुद्धरूपम् इति। किम् उक्तम्? औच्यत्। किञ्चित् तत्र एकः एव तत्र दोषः अस्ति। भवतु। अत्र मम प्रश्नः अत्र उञ्च् अस्ति तत्परः सार्वधातुक ङित् प्रत्ययः अस्ति। ङिति प्रत्यये परे अस्य उपधानकस्य किञ्चित् परिवर्तनं भवति वा न भवति? तदेव प्रश्नः। यस् आर् नो? जस्ट सिंपल। यस् आर् नो? नो नो न किञ्चित् परिवर्तनं न भवति। एषः धातुः इति धातुः नुम् आगमः इदितो नुम् धातोः इति सूत्रेण इदित्वात् नुम् आगमः अत्र भवति। यदि धातुः अनिदित् भवति तर्हि किं भवति? उपधानकारस्य हलन्त अनिदिताम् उपधानकारस्य ङिति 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 किति प्रत्यये परे लोपः भवति। अत्र लोपः न भवति। नकारः अत्र भवति एव। नकारस्य लोपः उपधानकारस्य लोपः न भवति। अतः किं करणीयम्? उञ्च् उन् प्लस् चकार तत्र मेलनं कृत्वा उञ्च् उञ्चत्। अनन्तरम् आ प्लस् उ आटश्च वृद्धिः तेन औञ्चत्। अपदान्तनकारस्य जलि परे किं भवति? शापदन्तस्य जलि तेन अनुस्वारः आदेशः भवति। अनन्तरम् अनुस्वारस्य अनुस्वारस्य इ परसवर्णः परस्वन्तेन औञ्चत्। एतदेव रूपम्। औञ्चत् इति रूपम्। अवगम्यते? यस्। भवान् किम् उक्तवान् वचस्पति? औञ्चत्। Yes. Did you say औञ्चत्? I don't know. That's why I'm asking. I heard औच्यत् something. Yes, औचत्. औच्यत्. I said. तत्र Yes. चे कथं भवति? न भवति। चे न भवति। ओके। न तु औञ्चत् न तु औच्यत्। औञ्चत् एव रूपम्। अवगम्यते? भवतु। फैन्। इदानीम् अथ तृतीयोऽध्यायः द्वितीयः पादः। अथ तृतीयोऽध्यायः द्वितीयः पादः। 151 कथं संस्कृते वदामः? एकपञ्चाधिकशतम्। 150 क्रुधमण्डार्थेभ्यश्च क्रुधमण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपतपदस्था भूवृषहनकमगमश्रुभ्य उकै लशतपदस्था भूवृषहनकमगमश्रुभ्यो उकै जल्पभिक्षकुट्टलुण्ट भृङ्गशाकन् जल्पभिक्षकुट्टकुण्डवृणाशाकन् प्रजोरिणिः
प्रचोरिणिः जिदृक्षि विश्रीन्व मा व्यथाव्यमपरिपू प्रसूभ्यश्च जिदृक्षि विश्रीर्णमाव्यथाभ्यस परिपूप्रससूभ्यश्च स्पृही गृहीपतिदयि निद्रा तन्द्रा श्रद्धाव्य आलुच स्पृहि गृहीपति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच धादेत्सि शदसदोरुः दार्ढेंसि शदसदोरुः सृगस्य दमरच स्रेघस्य दह्कमरश्च सृगस्य दमरच खमरच सृगस्य दमरच स्रेघस्य दह्कमरच मरच यथार्थ मरच सृगस्य दमरच स्रेघस्य दह्कमरच न तु खमरच क्रमच क्रमरच मरच क्षम्यतां खमरच भवतु पञ्चभासमिदो गुरच पञ्चभासमिदो घुरच विधि छिदेः गुरच विधि छिदेः घुरच येन नशजी सर्तिभ्यः वरप नश्जी सर्तिभ्यः क्वरप गत्वरश्च गत्वरश्च जागरूकः जागरूकः यजपदशां यङः यजपदशां यणः नमि कम्पिस्म्यज म्यजसकम हिंसदीपोरः नमि कम्पिस्म्यजस कमहिंसदीपोरः सनाशंस भिक्ष उहु सनाशंस उहु विन्दुरिच्छुः विन्दुरिच्छुः ख्याश्छन्दसि छन्दसि आदृगमहन जनः किकिनौ लिच्छ आद्रीगमहनजनः किनौ लिच्छ स्वपितृशोर्नजिङ् स्वपितृशोर्नजिन् श्रीबन्ध्योरारुः श्रीवन्द्योरारुः बियकृक् लुखनौ व्यक्लुकुलौ तेषभासपिसकसो वरच तेषभासपिकसो वरच अजिष्णु धातु ब्रुवां यो रियङ्गुवङ्गौ अचिश्रुधातु ब्रुवान् योर्यङ्युमनौ रिङ्क्षयग्लिङ्षु रिङ्क्षयरिङ्क्षु ऋतयुद्धातोः ऋत इद्धातोः वा भ्राश भ्रमु त्रसि त्रुटि लशः वा भ्राश भ्रमु क्रमु त्रसि त्रुटिलशः गुपो धूप विच्छिपनिपनिभ्य आयः गुपोधूपविपनिच्पनिभ्य आयः इषुगमयमां छः इषुगमयमाञ्छः वाघ्राद्मास्ताम्नाधान् दृश्यर्ति सर्ति शदसदां पिबजिग्रदम तिष्ठ वनय यच्छ पश्यर्
क्षधौषीय सीधाः पार्थात्मास्थाम्रादान्तदृश्यार्तिसर्ति पिबजिग्रधमतिष्ठमनयच्च पश्यच्च धौषीयसीदाः ग्रगीजावयी व्यदीवष्टि विचति वृश्चति पृच्छति भृज्यतीनां इति च ग्रहेर्जावजीव्यदिष्टविष्टविष्यति पृच्छति पृच्छति वृज्यतीनाम् इति च शेमुचादीनां क्षेमुचादीनाम् चेतुम्पादीनाम् उपसङ्ख्यानं कर्तव्यम् क्षेत्रिम्फादीनामुपसङ्ख्यानं कर्तव्यम् अस्माभिः सम्प्रसारणसूत्रपर्यन्तं दृष्टवन्तः 292 तत्र सम्प्रसारणधातुषु विचति व्यच् धातुः व्रश्च धातुः प्रच् तथा भृजति अस्ति कः धातुः ब्रश्च धातुः किल ब्रश्च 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 सृज मृज गज राज तत्रापि अस्ति ब्रश्च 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 धातुः एते चत्वारः धातवः सम्प्रसारणधातवः अस्मिन् गणे वर्तते तुदादिगणे तेषां रूपाणि एव दृष्टं मृच्छति वृश्चति पृच्छति भृज्यति कथं ब्रश्च धातोः रूपं भृज्यति भवति तद् दृष्टं कुत्र तुदादिगणे एव अस्माभिः दृष्टं पश्यतु ब्रश् धातुः गतवर्गे अस्माभिः दृष्टं ब्रश् धातुः ब्रश् प्लस लट् गणविकरण प्रत्ययः श भवति सम्प्रसारण धातुः अतः रेपस्य यनः रेपः अस्ति किल यन् वर्णः तस्य ऋकारादेशः ऋग्यन सम्प्रसारणम् इति सूत्रेण 6116 ग्रही वयि व्यदि तदेव सूत्रं तेन सम्प्रसारणादेशः इक्यनः सम्प्रसारणमिति सूत्रेण तत्र रेपस्य स्थाने ऋकारः भवति ऋकारस्यापि सम्प्रसारणसंज्ञा अस्ति अनन्तरं किं भवति ऋकार प्लस अ अचि परे पूर्वपर्योगो स्थाने सम्प्रसारणात् च इति सूत्रेण ऋकारः एव आदेशः भवति किल तेन किं भवति बृस् बृ इति रूपं बकार प्लस ऋ सम्प्रसारणात् इति सन्धिसूत्रं तत् अत्र मया न लिखितं 6137 अत्र न प्रवर्तते 6137 न सम्प्रसारणे सम्प्रसारणम् अत्र कथं भवति न भवति सम्प्रसारणात् क्षम्यतां 108 तदेव सूत्रमस्ति अकार प्लस ऋकार प्लस अ ऋकार प्लस सम्प्रसारणात् च सूत्रेण सन्धि ऋकार एव आदेशः भवति पूर्वपर्योगो स्थाने बकार प्लस बृश् इदानीं बृश् अस्ति तत्र किं भवति अत्र संयोगवर्णः अस्ति किन्तु एतत् पदान्ते नास्ति परवर्णः न तु जल् वर्णः अतः संयोगान्तस्य वा स्कोगसंयोगान्तयोः एतत् सूत्रं संयोगान्तस्य सूत्रम् अथवा स्कोगसंयोगाद्योः तदपि अस्ति किल त्रिपाद्याम् एतानि सूत्राणि अत्र न प्रवर्तन्ते अतः किं भवति सकारः जकारः अस्ति सकारस्य स्थाने शकारः आदेशः ष्टुत्वं कृत्वा भवति अनन्तरं शकारः जकारः अस्ति करि च सूत्रेण शकारस्य स्थाने जलि परे शकारस्य तेन जलां जश् जशि न तु करि च जलां जश् जशि इति सूत्रेण जलः स्थाने जशि जलां जश् जशि जश् वर्णे परे जलः स्थाने जश् आदेश भवति जश् इत्युक्ते जकारः एव तेन बृज् इति रूपं बृज्यति तत् एतावदेव बृज्यति इति रूपं सिद्ध्यति अवगम्यते शुत्वं करणीयं प्रथमम् अनन्तरं जष्ट्वं करणीयम् 8453 शुत्वं कृत्वा स्कोगो संयोगाद्योः अन्ते च न भवति
संयोगान्तस्य लोपः अपि अत्र न प्रवर्तते। उभयोः सूत्रयोः प्रसक्तिः अत्र न भवति। किमर्थं न भवति? एतत् एषः धातुः पदान्ते नास्ति, परवर्णः जल्वर्णः अपि नास्ति। अतः किं करणीयं? यथा अत्र पश्यतु, यदि ब्रश् धातुः भवति, ब्रश् धातुः अस्ति, ब्रश् प्लस्, इदानीं पश्यतु, ब्रश् प्लस् त निष्ठा प्रत्ययः, ता प्रत्ययः, ता प्रत्ययं योजयित्वा किं रूपं वदतु? वाचस्पति। ता प्रत्ययविषये अस्माभिः दृष्टम् अन्यस्मिन् वर्गे। ब्रश् प्लस् त वदतु राम, जानाति किं रूपं? ता प्रत्यय, कित् प्रत्ययं, कित् प्रत्ययः परः भवति, तेन कित् प्रत्यये परे सम्प्रसारणं भवति वा न भवति? भवति किल? ङिति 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 च कित् प्रत्यये अथवा कित् प्रत्यये परे सम्प्रसारणं भवति एव। भवति वा न भवति? भवति किल? भवति। सम्प्रसारणं कृत्वा किं रूपं? ब्र अस्ति किल? तत्र ऋकारस्य स्थाने तदेव बकार, रेप, पकारः, जकारः, अनन्तरं ता प्रत्ययः अस्ति। अत्र रेपस्य स्थाने कः आदेशः? ऋकारादेशः, तदेव सम्प्रसारणं, ऋज्ञ सम्प्रसारणं। क्षम्यताम्, अत्र अपि अस्ति सम्प्रसारणाच्च 6108, तेन ऋकारः एव आदेशः। बकार प्लस् ऋ, बकार प्लस् ऋ बृ, बकार प्लस् ऋ बृ, बृश् प्लस् त, इष्टा प्रत्यय, त प्रत्यय। अनन्तरं किं भवति? अत्र पश्यतु, अत्र संयोग वर्णः अस्ति, परवर्णः जल्, जल् वर्णः अस्ति। अत्र संयोग वर्णः अस्ति, परवर्णः न तु जल्, अच्, किन्तु अत्र जल्, जलि परे, जलि परे किं भवति वदतु? जलि परे अथवा पदान्ते स्कोः संयोगाद्योः अन्ते च इति सूत्रेण संयोगस्य आदिस्थ सकारस्य किं भवति? लोपः भवति। You forgot. That is why you don't remember. 8229 पश्यतु, स्कोः संयोगाद्योः अन्ते च तेन सकारस्य लोपः भवति, बृज् प्लस् त, अनन्तरं किं भवति? चोगकुः न भवति, भ्रश्च भ्रश्च सृज मृज इति सूत्रेण तत्र जकारस्य स्थाने शकारः आदेशः एव भवति। अनन्तरं तकार ष्ठुत्वं कृत्वा तेन दृष्ट इति रूपं, दृष्ट अवगम्यते, दृष्ट। अत्र लट्लकाररूपं बृज्यति, निष्ठारूपं बृष्ट। अत्र संयोगस्य आदिस्थ सकारस्य लोपः अभवत्, जलादि जलि परे इति सूत्रमस्ति। स्कोः संयोगाद्योः अन्ते च जलि परे अथवा जलि। अवगम्यते? अंडरस्टैंड? शरण जी, केन सूत्रेण जकार शकारः भवति? जकारः जकार कुत्र becomes shakara? No, because कुत्र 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 जकार जकार लोप, जकारस्य लोपः कुत्र अभवत्? न भवति, लोपः न भवति जकारस्य, सकारस्य एव लोपः, न तु जकारस्य। जकारस्य स्थाने भ्रश्च भ्रश्च सृज मृज यज राज ब्राजच्छ शां शः, तेन चकारादेशः भवति। जकारस्य लोपः कुत्र भवति? ओके। संयोगस्य संयोग
वर्णः अस्ति किल संयोगस्य आदिस्थसकारस्य एव लोपः भवति जलिपरे स्तोः संयोगाद्योः अन्ते च इति सूत्रेण संयोगात् जलिपरे अथवा पदान्ते च अथवा पदान्ते अत्र पदत्वं नास्ति किन्तु जल् वर्णः परवर्णः तेन संयोगस्य आदि वर्णः सकारः तस्य लोपः भवति लोपं कृत्वा ब्रिड्ज् यद्यपि ब्रश् धातुः इदानीं ब्रिड्ज् भवति तथापि धातुत्वम् अस्ति धातुः एव मया उक्तं किल कुक्कुरस्य पुच्छं कर्तयित्वा कुक्कुरः एव बुक्कति एव किल understand the dog tail is cut will the dog bark like a lion bukkati eva it will bark only bridge dhatuh eva atah brashch dhatuh brashcha iti sutrena jakarasya sthane shakaradeshah मूर्धन्य shakaradeshah bhavati atra jakarasya lopah kutra bhavati na bhavati Understood. वाचस्पति अवगम्यते भवान् जृम्बणं कृतवान् किं करणीयं प्रातःकालः सुप्तो इदानीमेव उत्थितः भवान् just joking okay yes Very nice. it's very difficult to learn grammar in the morning no that is right time my class starts 5:30 in the early morning grammar for me this time is my sleeping time even though I get sleep but the grammar keeps me awake but this time, but for you it gives you sleep no but grammar to be studied in the morning grammar or Vedanta whatever it is and japa also to be done in the morning kim karaniyam how many things you will do morning time is the best time up to 9 o'clock 4:30 to 9 o'clock once the time span is lost then that day is gone that is the best time so I don't lose that time either I use it for my swadhyaya study and classes because my classes are my swadhyaya after that the mind becomes very tamasic that time only it is sattva then slowly either rajas or tamas same thing in the night again I become sattva up to midnight I become sattvic okay right so understand the difference atra brashch tatra shuttam krutva anantaram jashtam krutva brijjati iti rupam kintu atra stogo संयोगाद्योः अन्ते च तत्तु अस्माभिः पूर्वं संहितायां विषये दृष्टवन्तः तत्र स्कोगो संयोगाद्योः इति सूत्रेण सकारस्य लोपः अनन्तरं षत्वम् अनन्तरं षुत्वम् इत्यादि कृत्वा दृष्ट इति रूपम् एतदेव एतावत् एव मस्ज् धातुः कुत्र अस्ति तदपि अस्मिन् गणे एव अस्ति मस्ज् धातु मस्ज् प्लस् श प्लस् अत्र किं भवति राम अस्ति वा रामः लोपः अभवत् अदर्शनं लोपः मस्ज् प्लस् आ प्लस् तत् अत्र मस्ज् किं भवति एषः धातुः न तु सम्प्रसारण धातुः अत्र संयोगः अस्ति भवतु किन्तु पदान्ते नास्ति परः जल् वर्णः अपि नास्ति तर्हि किं भवति सकारात् परः सकारः जकारः परः अस्ति इत्युक्ते संयोगः इत्युक्ते योगे सकारस्य योगः जकारेण सह वर्तते इत्युक्ते सकार इन् काण्टाक्ट् वित् जकार काण्टाक्ट् स्तुत्वं सकारस्य शकार आदेशः स्तुत्वं भवति स्तुत्वं कृत्वा शकारः जल् वर्णः परवर्णः जश् वर्णः अतः जलां जशी कृत्वा
शकारस्य स्थाने जकारादेश तेन मज्जति इति रूपम् मज्जति इति रूपम् रैट् मज्जति निमज्जति एतदपि पूर्वं दृष्टम् अस्माभिः तद्वदेव लश् धातुः अपि लश् धातुः एषः अपि न तु सम्प्रसारण धातुः यथा मश्च मज्जति भवति तद्वत् लश्च लज्जति भवति अत्रापि सकारस्य श्चुत्तं कृत्वा अनन्तरं जलां जषि कृत्वा लज्जति इति रूपम् अवगम्यते वाचस्पति यस् इदानीं वदतु मस् धातोः राम अस्ति वा मस् धातोः निष्ठारूपं किम् एतदपि दृष्टम् वयं दृष्टवन्तः मस्जि प्लस त प्रत्ययः किं रूपम् अत्र जल वर्णः परवर्णः अस्ति किल Yes. तेन किं भवति जल वर्णे परे So मश् धातोः mashta. मष्ट Mashta. कथं मष्ट Sakara will be lopa. सकारस्य लोपः भवति Okay. सकारस्य लोपं कृत्वा मज् प्लस् त भवति किन्तु Okay. मज् धातुः भ्रश्च भ्रश्च सृज मृज यज राज ब्राज तत्र नास्ति Nasti. Okay. तत्र नास्ति अतः क्षत्वं न भवति केवलं किं करणीयं कुत्वम् एव करणीयं चोगो कुहु एवं कृत्वा मग् प्लस् त Then karicha. न मग् प्लस् त किन्तु अत्र पश्यतु टु मस्जो अत्र ओ एषः धातुः ओदित् धातुः ओदित्वात् किं भवति निष्ठातकारस्य नकारः आदेशः भवति एतदपि दृष्टम् अतः मग् न तेन रूपं भवति मग्नः निमग्नः सबमर्ज्ड ओदित धातुस् निष्ठा प्रत्यय takara will become nakara rule radabhyam nishthato nah one sutram is there another sutra like that some sutram oditascha tadartameva atra okarah itvarna itrupena atra asti itrupa okarah itvarnah okarah kimartam asti kimartam o iti itvarnah atra किमर्थम ऊ नास्ति अथवा आ नास्ति ओदितश्च इति सूत्रमस्ति ओदित् धातोः निष्ठातकारस्य नकारादेशः भवति तेन मग्न इति रूपं न तु मष्ट मष्ट न भवति मक्तन् अपि न भवति मग्न निष्ठातकारस्य नकारादेशं कृत्वा अनन्तरं चर्तुं कथं भवति कैच न भवति मग्न एव रूपं भवतु तद्वत् लज् धातोः रूपं लस्ज लस्ज प्लस त प्रत्यय वदतु किं रूपं Lagna. लग्न वाट् लग्न जातक लग्न हॉरोस्कोप लग्न This last is not audit. Yes, it is. Oh no. लस्जपि ओदित् एव ओदित् धातुः ओदितश्च भवति तत्र लग्न एव तत्र किं भवति प्रथमं किं करणीयं स्कोगो संयोगो सकारस्य लोपं कृत्वा लज् एषः अपि ओदित् धातुः एव तत्र पश्यतु ओदित् अनन्तरं एषः धातुः भ्रश्च तत्र नास्ति अतः शब्दं न भवति चोगकुः इति सूत्रेण कुत्वम् एव भवति अनन्तरम् ओदित्वात् निष्ठातकारस्य नकारादेशः भवति तेन लग्न इति रूपम् लग्न संलग्न विलग्न इति अतः एतानि रूपाणि कृपया स्मरन्तु लग्न निष्ठारूपं लज्जति लट् रूपं तद्वत् मग्न निष्ठारूपं
मज्जति तद्वत् भृज्यति लट् रूपं ब्रश्च प्लस् त तद्रूपं किं तत् न उक्तं ब्रश्च प्लस् त भ्रष्ट तदपि उक्तं किल मया भ्रष्ट Yes, इति yeah. उक्तं पूर्वम् उक्तं तदपि उक्तं सम्प्रसारणं भवति सम्प्रसारण धातुः अत्र पश्यतु सम्प्रसारणं तेन भ्रष्ट इति उक्तं किल yes you see three dhatus lasj No, masj not brashta, brishta. sorry क्षम्यतां no brishta yes brishta iti right okay Yes. भवतु एतत् आवश्यकं वा Sorry, अत्र आवश्यकं वा अस्मिन् डॉक्युमेंट पञ्जिकायां shall I delete or it should be there Yes, please. Please be there. okay otherwise I'll copy this in separate file and send it to you keep this here it will look odd I'll send it okay इदानीं शे मुचादीनां कुत्र अस्ति सप्तम अध्यायस्य प्रथमपादस्य प्रथमपादे 59 58 किं सूत्रम् 58 7158 इदितो नुम् धातोः इदितो नुम् धातोः इति नुम् आगमः तत्र भवति 7158 आरभ्य कति पर्यन्तं कृपया सूत्रपाठं पश्यतु इदितो नुम् धातोः इति सूत्रं 7158 तत्र आरभ्य नुम् प्रकरणं तदेव नुम् प्रकरणं कति सूत्रपर्यन्तम् अस्ति गच्छति नुम् 83 इदितो नुम् धातोः इति 7158 अस्मात् सूत्रात् आरभ्य त्रयशीति सूत्रपर्यन्तं 7183 पर्यन्तं नुम् अस्ति राइट नुम् आगम प्रकरणम् अत्र नुम् उक्तं किम् उक्तम् अत्र नुम् सम्बन्धीनि कार्याणि सम्बन्धीनि नुम् आगमः भवति कदा भवति तदेव अत्र उक्तं त्रयशीति सूत्रपर्यन्तं नुम् अत्र पश्यतु 7159 एकोनषष्टितम सूत्रं शे मुचादीनां शे इत्युक्ते किं का विभक्तिः शे शे सप्तमी एकवचनं सप्तमी यथा राम रामे तद्वत् शे श इति तुदादिगणविकरणस्य प्रत्ययः शे मुचादीनाम् इत्युक्ते किं तुदादिगणे मुचादि अंतर्गणः अस्ति कृपया धातुपाठः अस्ति वा यदि धातुपाठः अस्ति कृपया पश्यतु तत्र अथवा दर्शयामि यत्र पश्यतु धातु स्क्रीन् पश्यतु स्क्रीन् तुदादि गणे गणस्य अंतर्गणः मुचादिः तत्र स्वादि अनन्तरं तुदादिः तत्र अस्ति मुचादि मुच्ल अत्र पश्यतु अथ मुचादयः तुदादि गणस्य अंतर्गणः मुचादिगणः मुच्ल इति धातोः आरभ्य मुचादयः अनुदात्ताः स्वरितेतः इत्युक्ते कति धातवः
पंच धातवः अस्मिन् गणे वर्तन्ते ते मुचादयः अतः मुचादीनां धातूनां शे इति ते तुदादिगण विकरणे प्रत्यये परे तत्र किं भवति धातोः नुम् आगमः भवति नुम् आगमः भवति मुच्ल मोक्षणे लुप्ल छेदने मुचादयः अनुदात्ताः स्वरितेत्तः इत्युक्ते एते धातवः परस्मैपदिनः वा आत्मनेपदिनः वदतु आत्मने उभयपद उभयपदिनः स्वरितेत्तः कर्तृभिप्राये क्रियापले स्वरितः अन्यतः आत्मने पदि स्वरितेत्तः आत्मनेपदिनः धातवः धातोः आत्मनेपदप्रत्ययः भवन्ति इत्युक्ते आत्मनेपदिनः परगामी क्रियापरे परस्मैपदी भवति परस्मैपदिनः भवति एते धातवः अतः इत्युक्ते उभयपदिनः इदानीं पश्यतु मुच्ल प्लस शा प्लस तिप् किं रूपं मुच् प्लस शे परे प्लस तिप् शे परे धातोः नुम् भवति नुम् कदा भवति कुत्र भवति बिफोर चकार विदचोन्त्यात् परः अन्त्य अचः परः भवति इत्युक्ते उकारात् परः अत्र मुञ्च मुञ्च प्लस आ प्लस ति अपदान्त नकारः जलि परे अनुस्वारः पश्चापदान्तस्य जलि अनन्तरम् अनुस्वारस्य इ परस्सवर्णः मुञ्च तेन मुञ्च प्लस अति मुञ्चति मुञ्चति मुञ्चतः मुञ्चन्ति इति रूपम् इति रूपाणि किल इदानीं पश्यतु शे सप्तमी एकवचनं मुचादीनां षष्ठी बहुवचनम् अनुवृत्तिः अस्ति नुम् पूर्वसूत्रात् अनुवृत्तिः नुम् भवति अङ्गस्य इति अधिकारे वर्तते अतः मुचादीनां शे नुम् एतेन सूत्रेण शे प्रत्यये परे परतः मुचादीनां धातूनां नुम् आगमः भवति when the gana vikarana pratyaya sha pratyaya follows these dhatus belong to sixth conjugation therefore gana vikarana sha the anga of the dhatus beginning with much dhatu will take num agama muchadi ganah nama tudadi ganasya kaschana antarganah it is an inner group asmin gane ashta dhatavah patitah santi 8 dhatus are there ये एकया कारिकया दीयन्ते 8 धातुस are there how it is 8 dhatus question comes we saw 5 we saw 5 but we saw only those dhatus 5 dhatus which are ubhayapadi but muchadigana did not end there that you didn't observe I was just waiting to say that muchadayah एते धातः उभयपदिनः किन्तु 154 पश्यतु मुचादयः तुदादयश्च वृत्ताः मीन्स एंडेड क्लोज्ड इत्युक्ते कृति किध पिश 5 + 3 8 धातुस् अत्र कृति धातु इज उदात उदाते therefore परस्मै therefore what परस्मैपदी धातुः किल yes किद धातु तदपि उदातेत् परस्मैपदी पिष् धातु तदपि उदातेत् परस्मैपदी किन्तु उदात इति अत्र उक्तं तेन किं तत्र कः भेदः अत्र उदातः इति उक्तः अत्र अनुदातः अत्र उदातः इत्युक्ते किं कृत् धातुः कृति धातुः सेट् किद् धातुः अनिट् पिष् धातुः सेट् एते सर्वे परस्मैपदिनः एव किन्तु एते पञ्चधातवः उभयपदिनः आहत्य कति धातवः सन्ति 8 धातवः सन्ति तदेव अत्र उक्तं मुचादि लुम्पतिश्चैव विन्दतिर्लिम्पतिस्तथा
सिञ्चत कृञ्चतिश्चैव किदिः पिशिर्मुषादयः इति धातोः अत्र एव धातवः उक्ताः सन्ति। एतेषां सर्वेषां विकरणप्रत्यये परे नुम् आगमः भवति। नुम् अयमागमः कुत्र भवति? अयमागमः मित् आगमः अस्ति, अतः मितच्चोन्त्यात् परः इति सूत्रेण अन्त्य अचः परः भवति। के धातवः सन्ति पश्यतु। मुच्ल मोक्षणे, अनन्तरं लुप्ल छेदने, विदल लाभे, लिप उपधेः, शिच सिञ्चति, सिञ्चतः सिञ्चति इति रूपम्। शरणे कृति न तु धातुपाठे तत्र ह्रस्व इकारः दृश्यते, दोषः एव। कृति दीर्घः भवति। कृपया एतत् पश्यतु, प्लीज नोट दिस। कृति दीर्घ मार्केट अंकितव्यम्। कृति किद परिघाते पिश अवयवे। इदानीं मुच् धातोः रूपं किं? मुञ्चति। राम भवान् वदतु लङ् रूपं। लङ् रूपं अमुञ्चत्, अमुञ्चताम्, अमुञ्चन्, अमुञ्च, अमुञ्चतम्, अमुञ्चः, अमुञ्चत, अमुञ्चः, अमुञ्चतम्, अमुञ्चत, अमुञ्चम्, अमुञ्चाव, अमुञ्चाम। वाचस्पति। एते उभयपदी मुञ्चति अथवा मुञ्चते, मुञ्चति अथवा मुञ्चते, तत्सर्वत्र टिप् अस्ति ते अपि। वाचस्पति लुप् धातुः, लुप् धातोः लोट् रूपं। लुम्पति अथवा लुम्पते, लोट् रूपं। लुम्पतु, लुम्पतां, लुम्पन्तु, लुम्प, लुम्पतं, लुम्पत, लुम्पानि, लुम्पाव, लुम्पाम। आत्मनेपद रूपं। लुम्पतां, लुम्पेतां, लुम्पन्तां, लुम्पस्य, लुम्पेथं, लुम्पध्वं, लुम्पै, लुपावहे, लुपामहे। वाचस्पति राम विद् धातोः लिङ् रूपम्। आत्मनेपदी, आत्मनेपद रूपं। विन्देत, विन्देयातां, विन्देरन्, विन्देथाः, विन्देयाथां, विन्देध्वं, विन्देय, विन्देवहि, विन्देमहि। सम्यक् उक्तवान्। लिप् धातुः आत्मनेपद रूपं, वाचस्पति लङ् रूपं। नमां लिम्पानि कर्माणि नमे कर्म फले स्पृहा, गीतायामपि अस्ति। डू नाट् टच नो कर्मा कैन टच मी, I don't touch spृहा for karma pala. Okay. भवान् लङ् रूपम्, आत्मनेपद लङ् रूपम्। अलिम्पत, अलिम्पेताम्, अलिम्पन्त, अलिम्पन्ताः, अलिम्पेथाम्, अलिम्पध्वम्, अलिम्पे, अलिम्पावहि, अलिम्पामहे। शिच् इति षकार अधिधातुः, धात्वादेः शः सः सूत्रेण सिच् भवति। अनन्तरं नुम् अगमं कृत्वा सिञ्चति अथवा सिञ्चते इति रूपम्। राम लिङ् रूपम्, आत्मनेपदी, आत्मनेपद रूपम्। सिञ्चेत, सिञ्चेयातं, सिञ्चेरन्, सिञ्चेताः, सिञ्चेयाथां, सिञ्चेध्वं, सिञ्चेय, सिञ्चेवहि, सिञ्चेमहि। यस्। कृत् धातुः वाचस्पति परस्मैपदी वा आत्मनेपदी? परस्मैपदी एव। एते त्रयः परस्मैपदी धातवः एव। इदानीं वदतु कृत् धातोः लिङ् रूपम्। कृन्तेत्, कृन्तेतां, कृन्तेयुः, कृन्तेः, कृन्तेतं, कृन्तेत, कृन्तेयं, कृन्तेव, कृन्तेम। कृत् धातुः राम लङ् रूपम्। लट्, लङ् लङ् लङ्, लङ्, अकिन्दति, sorry, अकिन्दत्, अकिन्दताम्, अकिन्दतन्, अकिन्दन्, अकिन्दन्, अकिन्दत्, अकिन्दताम्, अकिन्दन्, अकिन्दः, अकिन्दतम्, अकिन्दत,
अकिन्दम् अकिन्दाव अकिन्दाम अन्तिमधातुः पिष् धातुः वाचस्पति पिष् धातोः रूपं पिंशति अत्र अनुस्वारः दृश्यते किमर्थम् अनुस्वारस्य परस्वरः न भवति Because his shakar is not in the yai. यै वर्णः नास्ति अतः अनुस्वारः दृश्यते एव पिंश पिष् पिंशति पिंशतः पिंशति इति अत्र अनुस्वारस्य परस्वर्णः न भवति अतः अग्रे यै वर्णः नास्ति इति अन्तिमसूत्रं दृष्टम् अत्र एकं वार्तिकम् अस्ति वार्तिकम् आगामी कक्षायां पश्यामः शे तुम्पादीनाम् उपसंख्यानम् केचित् धातवः तुम्पादिगणे सन्ति एते धातवः तद्विषये आगामी कक्षायां पश्यामः ओके विल स्टॉप हियर अद्य कक्षा समापनं कुर्मः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम I could have done today and completed this and discuss Nijanta, that is 10th conjugation, but Vachaspati will be getting late. That's why I'm closing it now. Next class we will do. And after that, Churadigana. Churadigana is not complicated, but very elaborate. We'll see. You have Dhatupata with you? Physical Dhatupata? Yes, Vachaspati, do you have? I have. Yes, please. Because it's very important that certain things are there. And we'll Dhatupata we will see. Okay. Dhanyavadah. யாரோ ஃபோன் பண்ணாமா யாருமா யார் ஃபோன் பண்ணா